अस्याम् ईपीजी पाठशालायां भवतां समेषां स्वागतम्। मम नाम डॉक्टर रामानुज उपाध्यायः। साम्प्रतमहं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वेदविभागे सहायकाचार्यः अस्मि। इदं पत्रम् उपनिषत्सम्बद्धम् अस्ति। तत्र भार्गवी वारुणी विद्या इति विषयम् अङ्गीकृत्य वयं चर्चां कुर्मः। अस्याः विद्यायाः किं स्वरूपम्, अथ च अस्याः विद्यायाः प्रतिपाद्यविषयाः के च सिद्धान्ताः, एतत् सर्वम् अत्र मूलवाक्येन साकं विवेचयिष्यते। तत्र आदौ वयं जानीमः यत् परा अपरा भेदेन द्विधा विद्या, पराविद्या अपराविद्या। अपराविद्यात्वेन वेदानां वेदाङ्गानां च ग्रहणं भवति, अथ च पराविद्यारूपेण उपनिषदां बोधो जायते। इत्यत्र कारणं किं? तत्र वेदेषु त्रीणि काण्डानि प्रसिद्धानि सन्ति: ज्ञानकाण्डं, कर्मकाण्डम्, उपासनाकाण्डञ्च। विशेषरूपेण एतेषु काण्डेषु कर्मकाण्डस्यैव प्राधान्यं सर्वतोधिकं दृश्यते। वेदे वेदाङ्गेषु च परञ्च ज्ञानकाण्डस्य प्राधान्यम् उपनिषत्सु दृश्यते। अत एव पराविद्यारूपत्वम् आसाम् उपनिषदाम् अस्ति इति अवगन्तव्यम्। अन्यशास्त्रेषु अन्येषु ब्राह्मणग्रन्थेषु प्राणविद्यारूपेण उपासनायाः काचित् पद्धतिः तत्र वर्णिता। एवमेव वेदे त्रीणि काण्डानि सन्ति, तेन पराविद्यारूपत्वेन आसाम् उपनिषदां ग्रहणं जायते। उपनिषदाम् एका संज्ञा अस्ति ब्रह्मविद्या। तर्हि अत्र जिज्ञासा जायते, ब्रह्मणः विद्या ब्रह्मविद्या इति षष्ठीतत्पुरुषसमासः क्रियते, अथवा ब्रह्मप्रापिका या विद्या इत्यत्र मध्यमपदलोपसमासः क्रियते। ब्रह्मप्रापिका या विद्या वर्तते सा ब्रह्मविद्या। ब्रह्मविद्यापदेन उपनिषदां ग्रहणं जायते इति पूर्वमेव मया निवेदितं। तेन अत्र पराविद्यायाः किं स्वरूपम्, एतत् सर्वम् अत्र क्रोडीकृत्य विवेचयिष्यते। तत्र आदौ अस्याः विद्यायाः स्वरूपं किं, का च कथा इति तत्रादौ विविच्यते। इयं विद्या तैत्तिरीयोपनिषदि प्रसिद्धा अस्ति। तैत्तिरीयोपनिषत् कृष्णयजुर्वेदीय तैत्तिरीयशाखया सम्बद्धा अस्ति। तत्रापि इयम् उपनिषत् तैत्तिरीयारण्यकस्य अंशत्वेन प्रसिद्धा। तैत्तिरीयारण्यके 10 अध्यायाः सन्ति। तेषु सप्तम, अष्टम, नवमाध्यायानां तैत्तिरीय उपनिषद् इति संज्ञा अस्ति इति वयं जानीमः। अस्याम् उपनिषदि त्रयो वल्लीविशेषाः उपदिष्टाः सन्ति: शिक्षावल्ली, ब्रह्मानन्दवल्ली, भृगुवल्ली च। शिक्षावल्यां 12 अनुवाकाः सन्ति। अत्र गद्यमयेन इयम् उपनिषत् वर्णिता अस्ति। ब्रह्मानन्दवल्यां 9 अनुवाकाः सन्ति। भृगुवल्यां च 10 अनुवाकाः सन्ति। एतेषु त्रिषु वल्लीविशेषेषु भृगुवल्ली एव भार्गवी वारुणी विद्यासंज्ञया विभूषिता। अस्याः विद्यायाः प्रारम्भः भृगुर्वै वारुणिः वरुणं पितरम् उपससार अधीः भगवो ब्रह्मेति अनया ऋचा भवति। तत्र भृगुनामकः कश्चन ऋषिः बभूव। तस्य पितुः नाम वरुण इत्यासीत्। एकदा भृगोर्मनसि परमात्मानं प्राप्तं द्रष्टुं वा उत्कटाभिलाषा जागृता। स चायं ऋषिः स्वपितरं वरुणम् उपससार।
अर्थात महर्षि भृगुः स्वपितरं वरुणं निकषा ज्ञानप्राप्त्यर्थं गच्छति, प्रार्थनाञ्च करोति यत् अधीहि भगव ब्रह्मेति। हे भगवन्, कृपया ब्रह्मविद्यायाः उपदेशं कुरुत। वरुणश्च स्वपुत्रम् उपदिदेश। इमानि उपदेशवाक्यानि एव भार्गवी वारुणी विद्येति नाम्ना प्रथितानि सन्ति। इत्थलं परिचयेन भार्गवी वारुणी विद्यायाः किं महत्त्वम्? अस्तु तावत् अस्यां विद्यायाम् आदौ अन्नं ब्रह्मेति व्यजानात् इति उपदेशं वरुणस्य श्रुत्वा भृगुः ब्रह्मचर्यं समाचरन् शमदमादि यमनियमानां पालनञ्च कुर्वन् तपः अतप्यत। अस्मिन् उपदेशवाक्ये ब्रह्मलक्षणं समवीक्ष्य पुनः वरुणपार्श्वे गच्छति भृगुः। तत्र वरुणेन पुनः प्रोक्तं प्राणो ब्रह्मेति व्यजानात् इत्युपदेशं गृहीत्वा पुनः एतस्मिन् वाक्ये ब्रह्मलक्षणम् अनुभूय तपः प्रारभे। अनन्तरं भृगुः पुनः वरुणस्य सामीप्यं स्वीयां कृतकृत्यतां स्वीकरोति। अनन्तरं भृगुः वरुणस्य सामीप्यं सम्प्राप्य स्वीयां कृतकृत्यतां स्वीकरोति। पुनः वरुणेन प्रोक्तं मनो ब्रह्मेति व्यजानात्। एवं प्रकारेण विज्ञानं ब्रह्म, आनन्दं ब्रह्म। यदा वरुणः आनन्दं ब्रह्मेति व्यजानात् इति उपदेशं प्रदत्तवान् तदा आनन्दं ब्रह्मेति ब्रह्मलक्षणं निश्चित्य तस्मै भृगवे भार्गवी वारुणी विद्यायाः महत्त्वं फलञ्च उपदिष्टं। तथा च उक्तं सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता, स य एवं वेद प्रतितिष्ठति। एवं अग्रे अन्नस्य महत्त्वम्, अतिथिसेवायाः महत्त्वं, परमात्मनो विभूतीनाञ्च वर्णनम् उपदिष्टमस्ति। साम्प्रतं समाजे एतादृशानाम् उपदेशानाम् अनुपालनस्य अभावः सर्वत्र दृश्यते। येषां पालनेन सर्वतोभावेन लौकिकीं पारलौकिकीम् उन्नतिं च समाजः सम्प्राप्येत इति कामनया एव अस्याः भार्गवी वारुणी विद्यायाः उपदेशवाक्यानि अत्र प्रस्तुतानि सन्ति। एवं अस्याः विद्यायाः महत्त्वं प्रतिपाद्य मूलानुवाक्यानां व्याख्या प्रस्तूयते। तत्र आदौ शान्तिपाठः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः। अत्र ॐ इति शब्दः परमात्मवाचकः। परब्रह्म परमात्मा आवाम् आचार्यशिष्यौ युगपदेव न तु पृथक् पृथक् अवतु विपद्भ्यस्त्रायताम्। पुनः आचार्यशिष्यौ आवां सममेव भुनक्तु पालयतु निजकृपासुधाधारया। भुनक्तु इत्यस्य अर्थः पालयतु इति। नौ आवयोः आचार्यशिष्ययोः अधीतं वेदाध्ययनं तेजोमयम् अस्तु। आवां गुरुशिष्यौ मा विद्विषावहै परस्परं विद्वेषं मा करवावहै ॐ शान्तिः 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 इति त्रिधा पठितेन दैहिक-दैविक-भौतिकतापानां शान्तिर्भवति। साम्प्रतं केचन मन्त्रमिमं भोजनकाले पठन्ति। तत् अकरणान् मन्दकरणं श्रेयः इति लौकिकोक्त्या नातिमात्रम् आक्षिप्यते। यद्यप्ययं मन्त्रः अध्ययनकाले एव पठितव्यः। इदानीं प्रथमानुवाकस्य मूलपाठः प्रस्तूयते। भृगुर्वै वारुणिः पितरम् उपससार अधीहि भगवो ब्रह्मेति। तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनो वाचमिति। तं होवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति। स तपो अतप्यत स तपस्तप्त्वा। अस्य अनुवाकस्य व्याख्या क्रियते। वरुणस्य अपत्यं पुमान् वारुणिः भृगुः इत्यर्थः। महर्षि भृगुः निजपितरं वरुणम् उपसृत्य निवेदयामास। हे भगवन्, मां ब्रह्म अर्थात् ब्रह्मज्ञानविषयकम् उपदेशं मह्यं कुरुत। पिता वरुणः शाखाचन्द्रन्यायेन पूर्वम् अन्नप्राणचक्षुश्रोत्रमनोवाक्षु ब्रह्मबुद्धिं समुपदिश्य अनन्तरं ब्रह्मणः तटस्थलक्षणं प्राह। हे भृगो, यतः यस्मात् सकाशात्
इमानि भूतानि चिदचिदात्मकानि प्रादुर्भवन्ति येन परमात्मना पाल्यमानानि जीवन्ति प्रलयकाले च प्रयाणं कुर्वाणानि अभिसंविशन्ति अभीष्टतया एवं भूतं जगत् जन्मस्थितिलयकारणं विचारय यतो हि तद्भूतजन्मस्थितिलयकारणं ब्रह्म एव इति तटस्थलक्षणं श्रुत्वा स भृगुः तपः अतप्यत। अर्थात ब्रह्म आलोचितवान्। ब्रह्म आलोच्य भृगुः स्वपितरम् आगत्य किं कृतवान् इति अग्रे प्रस्तूयते। तत्र द्वितीयानुवाकस्य मूलपाठः। अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्ति इति। तद्विज्ञाय पुनरेव वरुणं पितरम् उपससार अधीहि भगवो ब्रह्मेति। अस्य व्याख्या क्रियते। भृगुः अन्नं ब्रह्म इति विचार्य व्यजानात् इत्यस्य अर्थः विज्ञातवान् इति। अन्नं ब्रह्म कथं तत्र उच्यते अन्नाद्येव खलु इमानि भूतानि जायन्ते प्रादुर्भवन्ति इत्यर्थः। अर्थात जीवानां प्रादुर्भावे सति अन्नेनैव इति प्राणान् धारयन्ति अथ च प्रयाणकाले अन्ने एव लीनं भवन्ति। तत्र वरुणप्रोक्तं जगज्जन्मादिकारणरूपं लक्षणं संगमयामास। तद्विज्ञाय लक्षणोपपत्तिभ्यां ब्रह्म विचारयामास। पिता प्रोवाच तपसा पुनर्ब्रह्म विचार्य यतो हि तप एव तत्प्राप्ति साधनं यतो हि तप एव ब्रह्म अर्थात तत्प्राप्ति साधनं तप एव। अनन्तरं तृतीयानुवाकस्य मूलपाठः प्रस्तूयते। प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्ति इति। तद्विज्ञाय पुनरेव वरुणं पितरम् उपससार अधीहि भगवो ब्रह्मेति। तं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपो अतप्यत स तपस्तप्त्वा। अस्य व्याख्या एवमस्ति। भृगुः तपो विधाय प्राण एव ब्रह्म इति विज्ञाय प्राणे एव ब्रह्मणो लक्षणं जगज्जन्मादिकारणरूपं संगमयामास। अत्र जिज्ञासा जायते प्राण एव ब्रह्म इति कथं। तत्र उच्यते नूनमेव प्राणादेव इमानि भूतानि प्रादुर्भवन्ति अनेन प्राणेनैव जातानि उत्पन्ना जीवाः प्राणान् धारयन्ति अथ च मरणोन्मुखे सति प्राणे एव ते लयम् आप्नुवन्ति। एवं विज्ञाय पुनः भृगुः स्वपितरं वरुणम् उपागमत्। एतदनन्तरं हे भगवन् अधीहि पिता तं प्रोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति। पुनः स भृगुः तपः अतप्यत। स तपो विधाय मनो ब्रह्मेति ज्ञातवान्। अत्रापि पितरं गतो भृगुः पित्रा पुनस्तपसे निर्दिष्टः इति भावः। प्रसंगेऽस्मिन् तपसः पुनः पुनः उपदेशः साधनातिशयत्वावधारणार्थः। यद्ब्रह्मणो लक्षणं निरतिशयं न भवति यावच्च जिज्ञासा न निवर्तते तावत् तप एव ते साधनम्। चतुर्थानुवाकस्य मूलपाठः। मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्ति अभिसंविशन्ति इति। तद्विज्ञाय पुनरेव वरुणं पितरम् उपससार अधीहि भगवो ब्रह्मेति। तं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपो अतप्यत स तपस्तप्त्वा। अस्य व्याख्या एवमस्ति। भृगुः तपो विधाय मनो ब्रह्म इति विज्ञातवान् यतो हि मनसा एव इमानि भूतानि प्रादुर्भवन्ति। इमानि भूतानि इति कथनस्य अयम् आशयः ब्रह्मादीनि स्तम्भपर्यन्तानि भूतानि अथ च येन मनसा जातानि जीवन्ति प्राणान् धारयन्ति वर्धन्ति इत्यर्थः। विनाशकाले च मनः प्रतिगच्छन्ति अर्थात् तादात्म्यमेव मनसः प्रतिपद्यन्ते इति भावः। उत्पत्तिस्थितिलयकालेषु यदात्मतां न जहति भूतानि तद्ब्रह्म विशेषेण ज्ञातुम् इच्छस्व। यदेवं लक्षणं ब्रह्म तत्मनद्वारेण प्रतिपद्यस्व। पुनः एतद्विज्ञाय वरुणः स्वपितरम् उपागमत्। अधीहि भगवो ब्रह्म अर्थात् पुनर्ब्रह्मोपदेशेन माम् अनुगृह्णन्तु
पुनः वरुणः स्वपुत्रं भृगुं प्रोवाच तपसा ब्रह्म विजिज्ञासस्व। अर्थात तपसा एव तद् ज्ञातुं शक्यं। तप एव ब्रह्म। पुनः भृगुः तपश्चकार। तपसानन्तरं विज्ञानमेव ब्रह्म इति विज्ञातवान्। पंचमानुवाक्यस्य प्रारंभो जायते। विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाध्येव खलु इमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यभिसंविशन्ति इति। तद्विज्ञाय पुनरीव वरुणं पितरम् उपससार अधीः भगवो ब्रह्मेति। तं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति। स तपो अतप्यत स तपस्तप्त्वा आनंदो ब्रह्मेति ज्ञातवान्। अस्य व्याख्या एवमस्ति। पित्रा निर्दिष्टो भृगुः तपः कृत्वा इदं विज्ञातवान् यत् विज्ञानं ब्रह्म। यतो हि विज्ञानाध्येव खलु इमानि भूतानि जायन्ते उत्पन्ने सति विज्ञानादेव इमानि जीवन्ति अर्थात् प्राणान् धारयन्ति पुनश्च मरणकाले विज्ञाने एव प्रविष्टानि भवन्ति। एवं विज्ञाय स च भृगुः पुनः स्वपितरं वरुणं समागत्य प्रोवाच भगवन् ब्रह्मज्ञानोपदेशेन मां पुनः कृतार्थयन्तु। वरुणः स्वपुत्रं भृगुम् अवोचत तपसा एव ब्रह्म विजिज्ञासस्व। अर्थात तपसा एव तद् ज्ञातुं शक्यम्। अतः तपो ब्रह्म। अत्र भृगुः पितुराज्ञया तपश्चकार। तपः कृत्वा आनंद एव ब्रह्म इति विज्ञातवान्। अनन्तरं षष्ठानुवाकस्य मूलपाठः प्रस्तूयते। आनंदो ब्रह्मेति व्यजानात् आनन्दाद्धीव खल्विमानि भूतानि जायन्ते आनंदेन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्ति इति। सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता। स य एवं वेद प्रतिष्ठति अन्नवान् अन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। व्याख्या एवमुच्यते। पित्रा निर्दिष्टो भृगुः तपसा विशुद्धात्मा सन् प्राणादिषु साकल्येन ब्रह्मलक्षणम् अपश्यन् शनैः शनैः अन्तः अनुप्रविश्य आनन्दं ब्रह्म इति तपसैव साधनेन विज्ञातवान्। आनन्दो ब्रह्मेति निश्चिकाय इत्यर्थः। तस्मिन् ब्रह्मणि जगज्जन्मादिकारणत्वं संगमयामास। तत्संगमनं च स्पष्टयति यतः आनन्दात् एव न तु अन्यस्मात् कारणात् इमानि भूतानि चिदचिदात्मकानि जायन्ते। तस्मात् जगज्जन्मकारणत्वं यतो वा इत्यादि निर्दिष्टं संघटते। आनंदेन कारणीभूतेन जातानि जीवन्ति अतः जगत्पालन हेतुत्वम् अस्मिन् अस्ति। आनन्दमेव प्रयन्ति अर्थात् प्रयाणं कुर्वाणानि अभिसंविशन्ति प्रविश्य लीयन्ते। अतः जगज्जन्मादि हेतुत्वात् आनंदो ब्रह्म एतद्विचार्य शांत जिज्ञासो भृगुः पुनः पितरं न उपससार। तस्मात् आनन्दस्य ब्रह्मत्वं वरुणसम्मतम् इति द्योतयितुमेव सैषा भार्गवी वारुणी विद्या भृगुणा विदिता वरुणेन प्रोक्ता इति भार्गवी वारुणी विद्या। इयं विद्या हृदयाकाशगुहायाम् आनन्दे अद्वैते प्रतिष्ठिता। यः एवं अन्योपि तपसैव साधनेन अनेनैव क्रमेण अनुप्रविश्य आनन्दं ब्रह्म वेद जानाति स एवं विद्या प्रतिष्ठानात् आनन्दे परमे ब्रह्मणि प्रतिष्ठति अर्थात् ब्रह्मैव भवति इत्यर्थः। अस्याः विद्यायाः दृष्टं फलम् एवम् उपदिष्टं यश्च एवं जानाति अन्नवान् भवति अन्नादो भवति। अन्नाद शब्दस्य अयम् अर्थः अन्नम् अत्तीति अन्नादः अर्थात् दीप्ताग्निर्भवति। प्रजया पुत्रादिना पशुभिः गवाश्वादिभिः ब्रह्मवर्चसेन तेजसा च स महान् भवति। अस्मिन् अनुवाके एव भार्गवी वारुणी विद्यायाः उल्लेखो दृश्यते। एतावत् पर्यन्तम् एव इयं विद्या। साम्प्रतं सप्तमानुवाकस्य मूलपाठः प्रस्तूयते। अन्नं न निन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद स प्रतिष्ठति। अन्नवान् अन्नादो भवति
महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। अस्य मूलपाठस्य व्याख्या प्रस्तूयते। अस्मिन् अनुवाके अन्नस्य प्रशंसा क्रियते। अन्नम् अर्थात् भक्षणीय पदार्थं न निन्द्यात्, भगवदीयं मत्वा भुञ्जीत अर्थात् सर्वविधं व्यञ्जनम् आदाय तुलसीपत्रं प्रक्षिप्य भगवन्तं विनिवेद्य प्रसादधिया तानि सर्वाणि व्यञ्जनानि भोक्तव्यानि इति तात्पर्यम्। एवं कृते रसादीनाम् अभावेपि प्रसादभावनया प्रसन्नचित्तेन च भोजनग्रहणेन स्वीयं रसं प्रददाति एव व्यञ्जनम्। इदम् अन्नं कदापि न अजीर्णतां प्राप्नोति, न वा कञ्चन रोगम् उत्पादयति। साम्प्रतं सर्वेभ्यो जनेभ्यः अयम् उपदेशः आचरणीयः एव। साम्प्रतं पशुवत् आचरन्ति भोजने जनाः, अनेनैव बहुविधा रोगाः शरीरे जायन्ते। अतः स्वास्थ्यरक्षायै शरीररक्षायै च अन्नं नैव निन्द्यात् इति तात्पर्यम्। अथ च भोजनार्थम् आगतं वस्त्रेण आच्छाद्यैव समाहरेत्, तद्व्रतं। प्राणो वा अन्नं, शरीरे च प्राणः प्रतिष्ठितः, तस्मात् प्राणो अन्नं। शरीरम् अन्नादम्, अग्रे उक्तमस्ति शरीरमप्यन्नं प्राणो अन्नादः। कस्मात्? प्राणे शरीरं प्रतिष्ठितम्। यतो हि प्राणं विना शरीरस्य नहि कश्चन उपयोगः। अतः एतावेव प्राणशरीरश्च अन्नादभावेन विराजिते स्तः। यतः एकः एकस्मिन् तिष्ठति, तस्मात् एतत् उभयं शरीरं प्राणश्च अन्नम् अन्नादश्च। अतो हेतो तद्ब्रह्मबुद्ध्या रक्षणीयम्। एतज्जानन् अन्नप्रजापशुभिर्ब्रह्मतेजसा च जनः संयुज्यते। अयमेव सारांशः अस्यानुवाकस्य। अष्टमानुवाकस्य मूलपाठः। अन्नं न परिचक्षीत तद्व्रतम्। आपो वा अन्नं ज्योतिरन्नादम्। अप्सु ज्योतिः प्रतिष्ठितं, ज्योतिषि आपः प्रतिष्ठिताः। तदेतम् अन्नम् अन्ने प्रतिष्ठितं। स य एतद् अन्नम् अन्ने प्रतिष्ठितं वेद प्रतिष्ठति। अन्नवान् अन्नादो भवति, महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्ति। व्याख्या एवं प्रस्तूयते। अन्नं भक्षणीयं पदार्थं हेयबुद्ध्या न विलोकयेत् इति तात्पर्यम्। भोजनार्थम् आगतं पदार्थं वस्त्रेण आच्छाद्य एव समाहरेत्। साम्प्रतमपि देवमन्दिरेषु अर्चकैः भगवतः भोजनवेलायां सर्वाणि वस्तूनि एकस्मिन् पात्रे संस्थाप्य वस्त्रेण आच्छाद्यैव आनेतव्यानि भवन्ति। तत्र इदमेव कारणं यत् अन्यः कश्चन स्वदृष्ट्या पदार्थान् न दूषयेत्। भोजने दृष्टिरपि कुत्रचित् हानिकरी भवति। अतः भोजनार्थं समागतम् अन्नं दृष्टिभीत्या वस्त्रेण आच्छाद्य ग्रहणं कर्तव्यम् इति तात्पर्यम्। इदानीं नवमानुवाकस्य मूलपाठः प्रस्तूयते। अन्नं बहुकुर्वीत तद्व्रतं। पृथिवी वा अन्नम्, आकाशो अन्नादः। पृथिव्याम् आकाशः प्रतिष्ठितः, आकाशे पृथिवी प्रतिष्ठिता। तदेतदन्नमन्ने प्रतिष्ठितं। स य एतद् अन्नम् अन्ने प्रतिष्ठितं वेद प्रतिष्ठति। अन्नवान् अन्नादो भवति, महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। व्याख्या एवं प्रस्तूयते। अस्यानुवाकस्य इदं तात्पर्यं यत् यश्च पुरुषः स्वजीवने अन्नादिभिः स्वीयं सम्पन्नताम् इच्छति, स च सर्वप्रथमं संकल्पं कुर्यात् यदहम् अन्नानि वर्धयिष्ये। अत एव अस्मिन् उपदेशे अन्नं बहुकुर्वीत इति वाक्यम् उपदिष्टमस्ति। अत्र अन्नम् अर्थात् भक्षणीयं बहुकुर्वीत। गोधूमतण्डुलादिकं गोमयोर्वरकेण बहु उत्पादयेत्। इत्यनेन गोधनरक्षणं कृषिबलप्रोत्साहनञ्च श्रुत्या एव निर्दिश्यते। पृथिवी वा अन्नम्, अत्र वा इत्यस्य अर्थः एव वै इत्यस्मिन् अर्थे वर्तते। अतः पृथिवी एव अन्नम्। इदानीं दशमानुवाकस्य मूलपाठः प्रस्तूयते। न कञ्चन वसतो प्रत्याचक्षीत तद्व्रतं।
तस्मात् यया कया च विधया बहुवन्नं प्राप्नुयात् आराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतोन्नं राद्धं मुखतोस्मा अन्नं राध्यते एतद्वै मध्यतोन्नं राद्धं मध्यतोस्मा अन्नं राध्यते एतद्वा अन्ततोन्नं राद्धं य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषी समाज्ञा अथ दैवी तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजापतिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमर इत्युपासीत पर्येणं म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रियाः भ्रातृव्याः स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं वित् अस्माल्लोकात् प्रेत्य एतम् अन्नमयम् आत्मानम् उपसंक्रम्य एतं प्राणमयमात्मानम् उपसंक्रम्य एतं मनोमय आत्मानम् उपसंक्रम्य एतं विज्ञानमय आत्मानम् उपसंक्रम्य एतम् आनन्दमयमात्मानम् उपसंक्रम्य इमान् लोकान् कामान् उकाम्यरूप्यनुसञ्चरन् एतत् सामगायन्नास्ते। अस्य अनुवाकस्य व्याख्या विधीयते। अस्मिन् अनुवाके अतिथिसेवायाः महत्त्वं फलञ्च वर्णितमस्ति। गृहे कञ्चन कमपि जनं भुञ्जानं न निषेधेत। अस्य अयं भावः यत् मदीये गृहे यदि कश्चन अतिथिः आगच्छति चेत् तदा तस्मै कटुवाक्यम् उच्चार्य न परावर्तयिष्ये इति नियमो धारणीयः। अतएव नीतिवचनमिदम् अतिथिर्यस्य भग्नाशो गृहात् प्रतिनिवर्तते स तस्मै दुष्कृतं दत्त्वा पुण्यमादाय गच्छति अनुकूलतां भजते। अतः अतिथिदेवो भव इति देवबुद्ध्या तस्य आतिथ्यं करणीयम् इति तात्पर्यम्। एतद् व्रतम् अर्थात् जीवने अयं नियमः पालनीयः। अत्र श्रुतिः यथेष्टभोजनं सर्वेषां विधत्ते अतो भूरि अन्नम् उत्पादयेत् इति निष्कर्षः। अग्रेपि एवमेव उच्यते तस्मात् यया कया च विधया बहुवन्नं प्राप्नुयात्। अनेन वाक्येन इदमप्यवगम्यते यत् न्यायोचितोपायेनैव अन्नसंग्रहः करणीयः, न केवलं कुटुम्बभरणाय परिवारपोषणाय च अपितु अतिथीनां स्वागताय अपि अन्नसंग्रहः कर्तव्यः इति घोषः। अभ्यागतस्य आगमने वासे च दत्ते अवश्यं हि अशनम् अर्थात् भोजनं तस्मै दातव्यम्। यतो हि अन्नवन्तो विद्वांसः अभ्यागताय अतिथये वा अन्नं सिद्धम् अस्ति एवं कथयन्ति, अन्नं नास्ति एवं न ब्रुवन्ति। इदानीम् अन्नदानस्य माहात्म्यम् उच्यते। सद्गृहस्थाः अस्मै अभ्यागताय अन्नं सिद्धम् अस्ति इति आचक्षते कथयन्ति। तदा मुखतः श्रद्धाभावेन प्रेम्णा च उक्तम् इदं पूर्वोक्तं वचनं निश्चयेन अन्नदात्रे प्राप्तुं भवति। अत्र श्रद्धायाः प्रकारः वर्णितः उत्तम मध्यम निकृष्ट भेदेन। ये च उत्तमश्रद्धया मध्यमश्रद्धया निकृष्टश्रद्धया च अतिथिसेवां कुर्वन्ति तेभ्यः तथाविधानि फलानि भवन्ति। यश्च इदं वेद अर्थात् जानाति अन्नदानस्य माहात्म्यम् अन्नस्य च माहात्म्यं स यथोक्तं फलं लभते। इदानीं ब्राह्मणः उपासना प्रकारः उच्यते। क्षेम इति वाचि क्षेमशब्दस्य अयम् अर्थः प्राप्तस्य रक्षणं क्षेमः। अतः तस्य पुरुषस्य वाचि क्षेमरूपेण तद्ब्रह्म तिष्ठति। तथा च उक्तं शङ्कराचार्यैः क्षेमो नाम उपात्तपरिरक्षणम्। एवं प्रकारेण तद्ब्रह्म उपासनीयम्। योगक्षेम इति प्राणापानयोः अर्थात् अनुपात्तस्य उपादानं
योगः अथवा एवमपि वक्तुं शक्यते अप्राप्तस्य प्राप्तिः योगः, प्राप्तस्य रक्षणं क्षेमः। एतौ योगक्षेमौ प्राणापानयोः सतो भवतो यद्यपि तथापि न प्राणापाननिमित्तावेव किन्तर्हि ब्रह्मनिमित्तावेव। तस्मात् ब्रह्म योगक्षेमात्मना प्राणापानयोः प्रतिष्ठितं। तच्च ब्रह्म हस्तयोः कर्मात्मना ब्रह्म तिष्ठति। गतिरिति पादयोः इति स्पष्टमेव। विमुक्तिरिति पायौ विसर्जनरूपेण पायौ तिष्ठति इति मानुषी। अर्थात् मनुष्येषु भवा मानुष्यः समाज्ञा ज्ञानानि विज्ञानानि अथवा उपासनानि सन्ति। अस्तु, अनन्तरञ्च देवेषु भवाः समाज्ञा उच्यन्ते। तृप्तिरिति वृष्टौ तद्ब्रह्मैव तृप्त्यात्मना वृष्टौ व्यवस्थितं। तथैव अन्येषु तेन तेन आत्मना ब्रह्मैव उपास्यम्। बलरूपेण विद्युतिः, यशोरूपेण पशुषु, ज्योतिरूपेण नक्षत्रेषु, प्रजापति अमृतम् अमृतत्वप्राप्तिः पुत्रेण, ऋणविमोक्षणद्वारेण आनन्दः सुखमिति एतत् सर्वं ब्रह्म एव। आकाशे सर्वम् इति सर्वेषाम् आधारभूतत्वेन आकाशे एव ब्रह्म तिष्ठति। अर्थात् आकाशोऽपि ब्रह्म एव। अनेन इदमेव सिद्ध्यति यत् ब्रह्मणः सत्ता सर्वत्र अस्ति। तद्ब्रह्म व्यापकं सत् सर्वत्र समानरूपेण तिष्ठतीति अभिप्रायः। तत्प्रतिष्ठेत्युपासीत सर्वेषाम् आश्रयभूतत्वात् तत्प्रतिष्ठारूपमेव। एवं यः विज्ञाय उपासनां करोति स जगति प्रतिष्ठां प्राप्नोति। महत्त्वगुणवत् तदुपासीत महान् भवति। नमनं नमः नमन गुणवत् तदुपासीत नम्यन्ते प्रहवी भवन्ति। अस्मै उपासित्रे कामाः काम्यन्ते भोग्या विषया इत्यर्थः। अर्थात् यश्च पुरुषः नमस्कारार्हं ब्रह्म इति रूपेण ब्रह्मणः उपासनां करोति तस्मै साधकाय तस्मै जनाय सर्वे कामाः नम्यन्ते। अर्थात् विनीतभावेन पार्श्वे आयान्ति। तद् ब्रह्म एव इति विज्ञाय यः उपासनां करोति स च ब्रह्मवान् भवति। तस्य परिमरः संहारशक्तिः उपासनीयः। यथा समुपासकस्य अप्रियाः म्रियन्ताम्। आचार्य शंकर पादानुसारं ब्रह्मणः परिमरः अर्थात् परिम्रियन्ते अस्मिन् पंचदेवताः विद्युत्, वृष्टिः, चंद्रमा, आदित्यो, अग्निः इत्येताः। एते पंचदेवाः ब्रह्मणः परिमराः सन्ति। अर्थात् मृत्युं प्राप्नुवन्ति इत्यर्थः। एवं विदः द्विषन्तः अद्विषन्तोऽपि सपत्ना यतो भवन्ति अतो विशेष्यन्ते द्विषन्तः सपत्नाः। एनं द्विषन्तः सपत्ना ते परिम्रियन्ते प्राणान् जहति। ये च अस्योपासकस्य अप्रियाः अनिष्टम् इच्छन्तो जनाः अप्रियबन्धुजना वा ते अपि म्रियन्ते। इदानीं मूलवाक्यं प्रस्तूयते। स यश्चायं पुरुषे यश्चासावादित्ये स एकः स च परमेश्वरः। यश्च मनुष्ये अस्ति तथा च असौ सः आदित्ये सूर्ये च अस्ति स एक एव। स एवं वित् पुरुषः एकं तत्त्वं विज्ञाय अस्मात् लोकात् देहं त्यक्त्वा अन्नमयम् आत्मानं सम्प्राप्य मनोमयम् आत्मानं विज्ञानमयम् आत्मानं आनन्दमयम् आत्मानं च सम्प्राप्य यथेच्छं रूपवान् भवति। अथ च सर्वेषु लोकेषु संचरन् निजेच्छया एतत् साम गायन् आस्ते निवसति मनोह्लादेन। अन्तिमम् इदं वाक्यं तत्र हौ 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 अहमन्नमहमन्नमहमन्नम् अहमन्नादो अहमन्नादो अहमन्नादः अहं श्लोककृत् अहं श्लोककृत् अहं श्लोककृत् अहमस्मि प्रथमजा ऋता पूर्वं देवेभ्यः अमृतसनामाय यो मा ददाति स एव मावाह अहमन्नादं महमन्नाद अहम् अन्नमान् अस्मि अहं विश्वं भुवनमभ्यमवाहं सुवर्णज्योतिः य एवं वेद इत्युपनिषद। अन्तिमम् इदं वाक्यम् अस्य व्याख्या क्रियते। अनुवाकेऽस्मिन् हाउ इति पदम् आगतम् अस्ति। तर्हि यथा सामवेदिनः गायन्ति हाउ हाउ एवं
तर्हि हाउ इति पदस्य कोऽर्थः इति जिज्ञासा जायते। हाउ इति पदम् आश्चर्यबोधकम् अस्ति। साधकः परमात्मना सह तादात्मभावं सम्प्राप्य स्वहृदयोद्गारं सामगानेन प्रकटयति। अत्यन्तम् आश्चर्यमिदम्। अहमेव अन्नं भक्षणीयं द्रव्यम् अथ च अहमेव भोक्ता अन्नादः, अर्थात् अन्नमपि अहमेव अन्नादोपि अहमेव। अत्र अन्नपदेन भोग्यादिवस्तूनां ग्रहणम् अन्नादेन च भोक्तृत्वम्, अतः समस्तपदार्थानां भोक्ता अहमेव एकमेव द्वितीयम् इति भावः। अन्नादयोः संयोगकर्ता अपि अहमेव। अहं प्रत्यक्षभूतेषु सर्वेषु पदार्थेषु प्रधानत्वेन गण्यमानः हिरण्यगर्भः अहमेव अस्मि। देवेभ्यः पूर्वम् अमृतस्य नाभिः अहमेव अस्मि। येषु सर्वेषु देवेषु च प्राधान्येन ब्रह्मा भवति, अतोऽत्र ब्रह्मा अहमेव। परमेश्वरोऽपि मदभिन्नमेव, अतः परमेश्वरोऽपि अहमेव। यश्च मह्यं किञ्चिदपि ददाति तस्मिन् पदार्थेऽपि अहमेव दाता, अहं देयमपि, अहं गृहीता अपि अहमेव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इति गीतोक्तं भगवतो वचनं सर्वथा अनुकूलतां भजति। यश्च केवलं सोदरतृप्तये एव अन्नं पचति तं स्वयमेव अहम् उदरस्थं करोमि। स केवलाघो भवति स केवलाघी ये पचन्त्यात्मकारणात् इति वाक्यस्यापि अयमेव आशयः। जगति यावन्ति वस्तूनि सन्ति सर्वाणि च मिथ्यात्वेन गृहीतानि सन्ति इति उपनिषदां घोषः। यावन्तश्च तैजसपदार्थाः सन्ति ते च सर्वे मम प्रकाशेनैव प्रकाशिताः भवन्ति। अत्र साधकः जीवः ईश्वरभावं सम्प्राप्य कृतकृत्यतां प्राप्नोति। एकमेवाद्वितीयम् इत्यस्य बोधो जायते। तेन ईश्वरजीवयोः अभिन्नता एव प्रकटिता अस्ति। अभेदे सत्येव एतानि वाक्यानि स्वतः मुखात् निर्गतानि भवन्ति ब्रह्मानन्दप्राप्तौ सत्याम्। स च जीवः ब्रह्मानन्दं प्राप्नोति। इदानीं शान्तिपाठः। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवादिशं हृतमवादिशं सत्यमवादिशं तन्मामावीत तद्वक्तारमावीत आवीन्माम् आवीद्वक्तारम्। अस्य पाठस्य व्याख्या एवमस्ति। नः अस्मभ्यं मित्रः वरुणः अर्यमा पितृदेवता प्रमुखः इन्द्रो देवराजः देवगुरुः बृहस्पतिः उरुक्रमो भगवान् विष्णुः उपेन्द्रः इमे सर्वे देवाः कल्याणरूपाः भवन्तु। तुभ्यं ब्रह्मणे नमः। हे वायो तुभ्यं नमस्काराः। यतो हि त्वं प्रत्यक्षप्रमाणसिद्धं ब्रह्मासि। त्वामेव प्रत्यक्षं ब्रह्म अवादिशम् अकथयम्। त्वमेव ऋतम् अवादिशम् उक्तवान् अभूवम्। अत्र ऋतं शब्दस्य तात्पर्यं यथा श्रुतं यथार्थम् अस्ति सत्यम् उक्तवान्। अतएव भवानपि मां श्रुतिवक्तारम् उपदेष्टारम् आवीत अरक्षीत। माम् अरक्षीत वक्तारं माम् अरक्षीत। अत्र शान्तिपाठः प्रस्तुतः सार्थः। अस्याः उपनिषदः प्रारम्भ एव शान्तिपाठेन जातः, समापनमपि अत्र शान्तिपाठेन जायते। आदावन्ते च शान्तिपाठेन स्वाध्यायस्य स्थिरत्वं सिद्ध्यति इति आचार्याणां समयः। न केवलम् अत्रैव अपितु इयं परिपाटी सर्वैरेव आचार्यैः स्वस्वग्रन्थप्रणयनकाले मङ्गलाचरणरूपेण पालिता। अतएव कुत्रचित् आदौ मङ्गलं कुत्रचित् अन्ते कुत्रचित् च मध्येऽपि भवति। अस्तु, इदानीम् इयं विद्या सम्पूर्णताम् एति। अत्र समेषामपि दशानुवाकानां संस्कृतव्याख्या मया यथा बुद्धि कृता। अस्मिन् पत्रे वरुणः स्वपुत्रं भृगुं ब्रह्मविद्याम् उपदिष्टवान्। अनेनैव क्रमेण तत्र सर्वादौ
उपनिषदां ब्रह्मविद्या पराविद्या वा रूपत्वं मया उपदर्शितम् अनन्तरञ्च ब्रह्मविद्यारूपेण कथम् आसाम् उपनिषदां ग्रहणम् इत्यत्र को हेतुः अथ च समेषाम् अनुवाकानां मूलपाठपुरस्सरं तेषां संस्कृतगिरा संस्कृतभाषया मया व्याख्या प्रस्तुता। अस्तु तावत् अनेनैव पत्रमिदं पूर्णताम् एति। धन्यवादः। नमस्कारः।